ओम स्वरूप निरूपण हेतवे श्री गुरवे नमः। ओम स्वरूप निरूपण हेतवे श्री गुरवे नमः। ओम स्वरूप निरूपण हेतवे श्री गुरवे नमः। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते। अथ देव्या कवचम्। ओम अस्य श्रीचंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यास उक्तमाथरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठ अङ्गत्वेन जपे विनियोगः। ओं नमश्चण्डिकायै। ओं यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचित् आख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः। उक्तानि एतानि नामानि ब्रह्मणा एव महात्मना। अग्नि दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसङ्कटे न आपदं तस्य पश्यामि शोकदुःखं भयं न हि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिर्प्रजायते। प्रेत संस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना भ्रामी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्न उपशोभिताः दृश्यन्ते रथम् आरूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं केटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्ति आयुधानि इत्थं देवानां च हिताय वै। महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयाम् अग्निदेवता दक्षिणे अवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी रक्षेत् उदीच्यां कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे च अग्रतः पातु विजयास्तातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे च अपराजिता शिखाम् उद्योतिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधारी ललाटे च भ्रुवौ रक्षेत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोः द्वारवासिनी कपोलौकालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्टे च चर्चिका अधरे च अमृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च ताळुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नलकूबरी स्कन्धयोः खड्गिनी रक्षेत् खड्गधारिणी उभौ स्कन्धौ बाहू मे वज्रधारिणी हस्तयोः दण्डिनी रक्षेत् अम्बिका च अङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेत् महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा भूतनाथा च मेढ्रं च गुदं महिषवाहिनी कठ्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीधरी च पाद अधस्थलवासिनी नखान् दंष्ट्रा कराळी च केशां चैव ऊर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जा वसा मांसानि अस्ति मेधांसि पार्वती
अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला ज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेत् मे धर्मधारिणी प्राणापानौ तथा व्यान समान उदानमेव च यशकीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रम् इन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेत् महालक्ष्मी भार्यां रक्षतु भैरवी मार्गं क्षेमङ्करी रक्षेत् विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदि इच्छेत् शुभम् आत्मनः कवचेन आवृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्र अर्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परम ऐश्वर्यम् अतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेषु अपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेन आवृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतः नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येषु अपराजितः जीवेत् वर्षशतं स अग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा केचराश्चैव जलजाश्च उपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेत् राज्ञः तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तसतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं दत्ते स शैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः इति श्रीवराहपुराणे हरिहरब्रह्मविरचितं देव्या कवचं सम्पूर्णं सर्वं जगदम्बार्पणमस्तु। अथ अर्गलास्तोत्रम् ओम अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तषडीपाणाङ्गत्वेन जपे विनियोगः। ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दात्री स्वाहा स्वदा नमोस्तुते मधुकैडभ विद्रावी विदातृ वरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुर निर्नाशी विदात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि वंदित अंग्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवदे देवी चण्डमुण्डनिवासिनी विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि नथेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वाम् अर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विषतां नाशं विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्ड दैत्य दर्पग्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी
परमेश्वरी रूपं देहि जयं देहि यशो देहि दुषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदा अम्बिके रूपं देहि जयं देहि यशो देहि दुषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दुषो जहि इंद्राणी पति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचंड दोर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजन उद्धाम दत्त आनंद उदये अंबिके रूपं देहि जयं देहि यशो देहि द्विषो जहि वधू मनोरमां देहि मनोवृत्त अनुसारिणी धारिणीं दुर्ग संसार सागरस्य कुलोद्भवां पुत्रान् देहि धनं देहि सर्वकामाक्ष देहि मे रूपं देहि जयं देहि यशो देहि द्विषो जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेत् नरः सा तु सप्तशती संख्या वरम् आप्नोति सम्पदाम् इति देव्या अर्गलास्तोत्रं सम्पूर्णं सर्वं जगदम्बार्पणमस्तु अथ कीलकम् ओम अस्य श्री कीलक मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठङ्गत्वेन जपे विनियोगः ओम नमश्चण्डिकायै मार्कण्डेय उवाच ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतत् विजानीयान् मंत्राणाम् अभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्ति उच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो न औषधं तत्र न किञ्चित् अभिविद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्काम् इमां हरः कृत्वा निमन्त्रयामास सर्वमेवं विदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न पुण्यस्य तां यतावत् नियन्त्रणां सोऽपि क्षेमम् अवाप्नोति सर्वमेवं न संशयः कृष्णायामा चतुर्दश्याम् अष्टम यां समाहितः ददाति प्रतिगृह्णाति न अन्यथा येषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदाय येनां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवापि अटतस्तस्य भयं क्वापि इह जायते न अमृत्युवशं याति मृतः मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीथ न कुर्वाणः विनश्यति ततो ज्ञात्वा एव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभं शनैस्तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानिः परो मोक्षः स्तूयते सा न किं जनैः इति देव्या कीलकस्तोत्रं सम्पूर्णं सर्वं जगदम्बार्पणमस्तु ध्यान श्लोकम् मातर्मे मधुकैटभग्नि महिषप्राणापहार उद्यमे हेला निर्मित धूम्रलोचनवदे हे चण्डमुण्डार्दिनी निःशेषीकृत रक्तबीजदनुजे नित्ये निशुम्बापहे शुम्भग्न ध्वंसिनी संहर आशु दुरितं दुर्गे नमस्तेऽम्बिके இது முடிஞ்சு மந்திரம் ஓம் ஐம் ஹ்ரீம் க்ளீம் சாமுண்டாயை விச்சே இதை 11 தரம் மனசுக்குள்ள ஜபிக்கணும். अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः मधुकैटभवधः ओम नमश्चण्डिकायै विनियोगः. ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः. ध्यानम् ओम खड्गं चक्रगदायुषु चापपरिगान् शूलं भुशुण्डीं शिरः शङ्खं सन्ददतीं करैः त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिम् आस्यपाददशकां सेवे महाकालिकां यामस्तौत् स्वपिते हरौ कमलजः हन्तुं मधुं कैडभम्. ओम नमश्चण्डिकायै. ओम ऐं श्री मार्कण्डेय उवाच सावन्निस्तूर
सावन्निः सूर्यतनयः यो मनुः कथ्यते अष्टमः निशामय तदुत्पत्तिं विस्तरात् गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोचिषे अन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा अभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रान् इव उरसान् बभूवुः शत्रवो भूपाः कोला विद्वंसिनस्तदा तस्य तैः अभवत् युद्धम् अतिप्रबलदण्डिनः न्यूनैः अपि स तैः युद्धे कोला विद्वंसिभिः जितः ततः स्वपुरमायातः निजदेश अधिपो अभवत् आक्रान्तः स महाभागः तैः तदा प्रबल अरिभिः अमात्यैः बलिभिः दुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलं च अपहृतं तत्रापि स्वपुरे ततो मृगया व्याजेन हृतः स्वाम्यः स भूपतिः एकाकी हयम् आरुह्य जगाम गहनं वनं स तत्र आश्रमम् अद्राक्षीत् द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्य उपशोभितं तस्थौ कञ्चित् स कालंश्च मुनिना तेन सत्कृतः इतश्च विचरन् तस्मिन् मुनिवर आश्रमे सो अचिन्तयत् तदा तत्र मम तु आकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैः तैः असद्वृत्तैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः खान्भोगान् उपलप्स्यते ये मम अनुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं ते अद्य कुर्वन्ति अन्यमहीभृताम् असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सो अधिदुःखेन क्षयं कोशो गमिष्यति एतच्च अन्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्र आश्रम अभ्यासे वैश्यमेकं ददर्श स पृष्ठः तेन कस्त्वम्बोः हेतुश्च आगमने अत्र कः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इति आकर्ण्यवचस्तस्य भूपतेः प्रणयामुदितं प्रत्युवाच तं वैश्यः प्रश्रय अवनतो नृपं वैश्य उवाच समाधिर्नाम वैश्यो अहम् उत्पन्नो धनिनां कुले पुत्रदारैः निरस्तश्च धनलोभात् असाधुभिः विहीनश्च धनैः दारैः पुत्रैराधाय मे धनं वनम् अभ्यागतो दुःखी निरस्तश्च आप्तबन्धुभिः सो अहं न वेद्मि पुत्राणां कुशल अकुशलात्मिकां प्रवृत्तिं स्वजनानां च धाराणां च अत्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे सुताः राजोवाच यैः निरस्तः भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसं वैश्य उवाच एवमेतत् यथा प्राह भवान् अस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैः निराकृतः पतिः स्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतत् न विजानामि जानन्नपि महामते यत्प्रेम प्रमणं चित्तं विगुणेषु अपि बन्धुषु तेषां कृते मे निश्वासः धर्मनस्यं च जायते करोमि किं यत्न मनः तेषु अप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्यो असौ स च पार्थिवसत्तमः कृत्वा तूथौ यथा न्यायं यथा अर्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुः वैश्यपार्थिवौ राजोवाच भगवन् स्वामहं प्रष्टुम् इच्छामि एकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय तथां विना मम त्वं गतराज्यस्य राज्याङ्गेषु अखिलेषु अपि जानतो अपि यथा अज्ञस्य किम् एतत् मुनिसत्तम अयं च निकृतः पुत्रैदारैः भृत्यैः तथा उञ्जितः स्वजनेन च सन्त्यक्तः तेषु हार्दी तथापि अति एवमेष तथा अहं च द्वौ अपि अत्यन्तदुःखितौ दृष्टदोषे अपि विषये मम तु आकृष्टमानसौ तत्किम् एतत् महाभाग यन्मोहो ज्ञानिनोरपि मम अस्य च भवति
भवति एषा विवेक अन्धस्य मूढता। ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोः विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्दाः प्राणिनः चेति केचित् रात्रौ अन्धाः तथा अपरे केचित् दिवा तथा रात्रौ प्राणिनः तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशु पक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यम् अन्यत् तथा उभयोः ज्ञाने अपि सति पश्य एतान् पतङ्गान् श्रावचञ्चुषु कणमोक्ष आदृतान् मोहात् पीड्यमानान् अपि क्षुधा मानुषां मनुजव्याघ्र स अभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय ननु एतान् किं न पश्यसि तथापि ममत्व आवर्ते मोहगर्ते निपातिताः मया महामाया प्रभावेण संसारस्थितिकारिणा तन्न अत्र विस्मयकार्यः योगनिद्रा जगत्पतेः महामाये हरेः च एषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगत् एतच्चराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुर्भूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरीश्वरी। राजोवाच भगवन् का हि सा देवी महामाया इति याम्बवान् ब्रवीति कथमुत्पन्ना सा कर्म अस्याश्च किं द्विज यत्प्रभावास च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तः ब्रह्मविदाम्बर। ऋषिर्वाच नित्या एव सा जगन्मूर्तिः तया सर्वमिदं ततं तथापि तत्समुत्पत्तिः बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्ना इति तदा लोके सा नित्यापि अभिधीयते योगनिद्रां यदा विष्णुः जगति एकार्णवीकृते आस्थीर्यशेषम् अभजत् कल्पान्ते भगवान् प्रभुः तदा द्वौ असुरौ घोरौ विख्यातौ मधुकैडभौ विष्णुकर्णमूल उद्भूतौ हन्तुं ब्रह्माणम् उद्यतौ स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तौ असुरौ च उग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधेन अर्थाय हरेः हरिनेत्रकृत आलयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वम् अक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यान् उच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वया एतद् धार्यते विश्वं त्वया एतत् सृज्यते जगत् त्वया एतत् पाल्यते देवी त्वम् अस्सि अन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतो अस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा त्वं श्रीः त्वम् ईश्वरी त्वं ह्रीः त्वं बुद्धिबोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिः त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषुण्डी परिगायुधा सौम्या सौम्यतर अशेष सौम्येभ्यः तु अतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सत् असत् अखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पाति अत्ति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वं तोतुम् इह ईश्वरः विष्णुः शरीरग्रहणम् अहम् ईशान एव च कारितास्ते यतः अतस्त्वां कः स्तोतुं शक्तिमान् भवेत्
सा त्वम् इत्थं प्रभावैः स्वैः उदारैः देवी संस्तुता मोहय एतौ दुरादर्शौ असुरौ मधुकैडभौ प्रबोधं च जगत्स्वामी नियताम् अच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महा असुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैडभौ नेत्र आस्य नासिका बाहु हृदयेभ्यः तथा उरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो अव्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तः जनार्दनः एकार्णवे अहिशयानात् ततः स ददृशे च तौ मधुकैडभौ दुरात्मानौ अतिवीर्य पराक्रमौ क्रोध रक्तक्षणौ अर्थुं ब्रह्माणं जनित उद्यमौ समुत्थाय ततः युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तवपि अतिबल उन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वर अस्मत्तः व्रियताम् इति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यौ उभौ अपि किम् अन्येन वरेण अत्र एतावद्धि वृतं मम ऋषिरुवाच वञ्चिताभ्याम् इति तदा सर्वम् अपोमयं जगत् विलोक्यताभ्यां गतितः भगवान् कमलेक्षणः आवां जगिन यत्र उर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेति उक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ये जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभाववस्याः देव्यास्तु भूय शृणु वदामि ते ऐं ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैडभवतो नाम प्रथमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः महिषासुरसैन्यवधः। ओं नमः चण्डिकायै। ओं मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ध्यानम् ओम अक्षस्रक्परशुं गदायुषकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलझं घण्टाञ्जुरसुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्तैर्प्रसन्नाननां सेवे सौरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ओं ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णम् अर्धशतं पुरा महिषे असुराणाम् अधिपे देवानां च पुरन्दरे तत्र असुरैः महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो अभूत् महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गताः तत्र यत्र ईश्य गरुडध्वजौ यथावृत्तं तयोः तद्वत् महिषासुरचेष्टितं त्रिदशाः कथयामासुः देव अभिभव विस्तरम्। सूर्य इंदु अग्नि अनिल इंदूनां यमस्य वरुणस्य च अन्येषां च अधिकारान् स स्वयमेव अधितिष्ठति। स्वर्गात् निराकृताः सर्वे तेन देवगणाः भुवि विचरन्ति यथा मर्त्याः महिषेन दुरात्मनाम्। एतद्वः कथितं सर्वम् अमरारि विचेष्टितं शरणं वः प्रपन्नाः स्मः वदस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शुम्भश्च भ्रुकुटिकुटिलाननौ ततो अधिककोपपूर्णस्य चक्रिणः वदनात्ततः निश्चक्राम महातेजः ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्च ऐक्यं समागच्छत। अतीव तेजसक्कूटं ज्वलन्तं इव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्त दिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभूत् नारी व्याप्तलोकत्रयं त्विषा यदभूत् शाम्भवं तेजः तेन अजायत तन्मुखं यां येन च अभवन् केशाः बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं च
ऐन्द्रेण च अभवत् वारुणेन च जङ्गोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तद अङ्गुल्यो अर्कतेजसा वसूनां च कर अङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोर्तेजः श्रवणौ अनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशि समुद्भवां तां विलोक्य मुदं प्रापुः अमराः महिषार्दिताः शूलं शूलात् विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तदा इषुदी वज्रम् इन्द्रः समुत्पाद्य कुलिशात् अमराधिपः ददौ तस्यै सहस्राक्षः घण्टाम् ऐरावतात् गजात् कालदण्डात् यमोदण्डं पाशं च अम्बुपतिर्ददौ प्रजापतिश्च अक्षमालां ददौ ब्रह्मा कमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याः चर्म च निर्मलं क्षीरोदश्च अमलं हारम् अजरे च तथा अम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकम् अनुत्तमम् अङ्गुलीयकरत्नानि समस्तासु अङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं च अतिनिर्मलम् अस्त्राणि अनेकरूपाणि यथा अभेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरसि उरसि च अपराम् अददत् जलधिः तस्यै पङ्कजं च अतिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददौ अशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशः महामणिविभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीम् इमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननाद उच्चैः स अट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृष्णम् आपूरितं नभः अमायता अतिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कंपिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा ताम् ऊचुः सिंहवाहिनीं तुष्टुवुः मुनयश्च एनां भक्तिनम्र आत्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यम् अमरारयः सन्नद्ध अखिलसैन्यास्ते समुत्तस्तुः उद आयुधाः हा किम् एतत् इति क्रोधात् आभाष्य महिषासुरः अभ्यधावत तं शब्दम् अशेषैः असुरैः वृतः स ददर्श तथो देवीं व्याप्तलोकत्रयं त्विषा पादाक्रान्त्या नथभुवं किरीट उल्लिखित अम्बरां क्षोभित अशेषपातालां धनुर्ज्या निस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्र अस्त्रैः बहुधा मुक्तैः आदीपितदिगन्तरं महिषासुरसेनानीः चुच्चुराख्यो महाअसुरः युयुधे च अमरश्च अन्यैः चतुरङ्गुलबलान्वितः रथानाम् अयुतैः षड्भिः उदग्र आख्यो महाअसुरः अयुध्यथ अयुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः असिलोमा महाअसुरः अयुधानां शतैः षड्भिः बाष्कलो युयुधे रणे गजवाजी सहस्र ओगैः अनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् अयुध्यथ बिडाल आख्यो अयुधानां च पञ्चाशद्भिः अथ अयुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र अयुतशः रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुरः असुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्र अभूत् महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिः मुसलैस्तथा युयुधुः संयुगे देव्या
खड्गैः परशुपट्टिशैः केचित् चिच्चिपुः शक्तिः केचित् पाशांस्तथा अपरे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्थानि शस्त्राणि अस्त्राणि चण्डिकां लीलया एव प्रचिच्छेद निजशस्त्र अस्त्रवर्षिणी अनायस्त आनना देवी स्तूयमाना सुरर्षिभिः मुमोच असुरदेहेषु शस्त्राणि अस्त्राणि च ईश्वरी सोऽपि क्रुद्धः दुतसटः देव्या वाहनकेसरी चचार असुरसैन्येषु वनेषु इव हुताशनः निःश्वासान् मुमुचेयांश्च युध्यमाना रणे अम्बिका ते एव सद्यः सम्भूताः गणाः शतसहस्रशः युयुधुस्ते परशुभिः बिन्दिपाल असि पट्टिशैः नाशयन्तः असुरगणान् देवी शक्ति उपबृंहिताः अवादयन्तः पटहान् गणाः शङ्कास्तथा अपरे मृदङ्गांश्च तथा एव अन्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशः निजगानमहा असुरान् पातयामास चैव अन्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा च अन्यान् अकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैः तथा अपरे विपोतिता निपातेन गदया भुविशेरते वेमुश्च केचित् रुधिरं मुसलेन वृषं हताः केचित् निपतिताः भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शर ओगेन कृताः केचित् रणाजिरे शेन अनुकारिणः प्राणान् मुमुचुः त्रिदश अर्दनाः केषांश्चित् बाहवश्चिन्ना छिन्नग्रीवास्तथा अपरे शिरांसि पेतुः अन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्तु अपरे पेतुः उर्व्यां महासुराः एकबाहु अक्षिचरणाः केचित् देव्या द्विधा कृताः चिन्ने अपि च अन्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुः देव्या गृहीत परम आयुधाः न नृतुश्च अपरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिरिष्टिपाणयः तिष्ठ तिष्ठ इति भाषन्तः देवीम् अन्ये महासुराः पातितैः रथनागाश्वैः असुरैश्च वसुन्धरा अगम्यासा अभवत् तत्र यत्र अभूत् स महारणः शोणित ओगा महानद्यः सद्यस्तत्र प्रसुस्रुवुः मध्ये च असुरसैन्यस्य वारण असुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथा अम्बिका निन्येक्षयं यथा वह्निः तृणधारु महाचयं स च सिंहः महानादम् उत्सृजन् दुतकेसरः शरीरेभ्यो अमर अरीणाम् असूनिव विचिन्वति देव्या गणैश्च तैः तत्र कृतं युद्धं महासुरैः यथा येषां तुतुषुः देवाः पुष्पवृष्टिमुचोदिवि ओम ऐमिति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः महिषासुरवधः। ओं नमश्चण्डिकायै ध्यानम्। ॐ उद्यद्भानुसहस्रकान्तिम् अरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोदरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्ददति त्रिनेत्रविलसत् वक्त्रारविन्दश्रियं देवीं बग्धहिमांशुरत्नमुकुटां वन्दे अरविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चिच्चुरः कोपात् ययौ योद्धुम् अथ अम्बिकां स देवीं शरवर्षेण ववर्षे समरे असुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा तथो देवी लीलया एव शरोत्करान् जगानतुरगान् बाणैः यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यः ध्वजं च अतिसमुत्सृतं विव्याध चैव गात्रेषु छिन्नधन्वानम् आशुगैः सञ्छिन्नधन्वा विरतः हत अश्वः हतसारथिः
अभ्यधावत तां देवीं खड्गचर्मधरो असुरः सिंहम् आहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगान भुजे सव्ये देवीमपि अतिवेगवान् तस्या खड्गो भुजं प्राप्य फफाल नृपनन्दन ततो जग्राह शूलं सह कोपात् अरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्या महासुरः जाज्वल्यमानं तेजोभि रविबिम्बम् इव अम्बरात् दृष्ट्वा तदा तद् आपतत्शूलं देवी शूलम् अमुञ्चत तत्शूलं च तदा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढः चामरस्त्रिदश अर्दनः सोऽपि शक्तिं मुमोच अथ देव्याः ताम् अम्बिका द्रुतं हुङ्कार अभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि च सा अचिरत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेन उच्चैस्त्रिदश अरिणा युध्यमानौ ततस्थौ तु तस्मात् नागान् महीं गतौ युयुधाते अतिसम्रब्धौ प्रहारे अतिदारुणैः ततो वेगात् कम् उत्पत्य निपत्य च मृग अरिणा करप्रहारेण शिरः चामरस्य पृथक् कृतम् उदग्रश्च रणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैः चूर्णयामास च उद्धतं बाष्कलं बिन्दिफालेन बाणैस्ताम्रं तथा अन्धकम् उग्र आस्यम् उग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्य असिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं च उभौ शरैर्निन्ये यमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैः तथा अपरान् लाङ्गूलताडितांश्च अन्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चित् अपरान् नादेन भ्रमणेन च निःश्वासपवनेन अन्यान् पातयामास भूतले निपात्य प्रमथानीकम् अभ्यधावतसो असुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततो अम्बिका सोऽपि कोपात् महावीर्यः कुरच्छुण्णमहीतलः शृङ्गाभ्यां पर्वतान् उच्चान् चिक्षेप च ननाद च वेगभ्रमणविच्छुण्णा महीतस्य व्यशीर्यथ लाङ्गूलेन आहतश्च अब्धिः प्लावयामास सर्वतः दुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्गणाः श्वास अनिलाः ताश्चतशः निपेतुः नवसो अचलाः इति क्रोधसम् आत्मातम् आपतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदा अकरोत् सा क्षिप्त्वा तस्य वै पाशं तं बबन्ध महासुरं तथ्याजमाहिषं रूपं सोऽपि बद्धः महामृदे ततः सिंहो अभवत् सद्यः यावत् तस्य अम्बिकाशिरः चिनत्ति तावत् पुरुषः खड्गपाणिः अदृश्यत तथ एव आशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सो अभूत् महागजः खरेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु खरं देवी खड्गेन निरकृन्तथ ततो महासुर भूयः माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहास अरुणलोचना ननर्द च असुरः सोऽपि बलवीर्य मद उद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान् सा च तान् प्रति प्रहितान् स्तेन चूर्णयन्ति शरोत्करैः उवाच तं मदोद्धूतं दूत मुखराग आकुल अक्षरं देवी उवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबामि अहं मया त्वयि हते अत्रैव गर्जयिष्यन्ति आशुदेवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सा आरूढा तं महासुरं पादेन आक्रम्य कण्ठे
च शूलेन एनम् अताडयत् ततः सोऽपि पद आक्रान्तः तया निजमुखात्ततः अर्धनिष्क्रान्त एव आसीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एव असौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हा कृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरादेवीं सह दिव्यैः महर्षिभिः जगुः गन्धर्वपतयः ननृतुश्च अप्सरोगणाः। इति जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु. இதுக்கு பின்னாடி ஐகிரி நந்தினி ஸ்லோகம் ஒரு ஸ்லோகம் ஃபர்ஸ்ட் லாஸ்ட் சொல்லுவா. अथ चतुर्थोऽध्यायः देवी स्तुतिः. ओं नमः चण्डिकायै. ओं कालाभ्राभां कटाक्षैः हरिकुलभयदां मौलिबद्ध इन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैः उद्वहन्तीं त्रिनेत्रां सिंहस्कन्धादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः. ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते अतिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनम्रशिरोधरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः. देव्या यया तथमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विददातु शुभानि सा नः. यस्या प्रभावमतुलं भगवाननन्तः ब्रह्मा हरश्च न हि वक्तुम् अलं बलं च सा चण्डिका अखिल जगत्परिपालनाय नाशाय च अशुभभयस्य मतिं करोतु. या श्रीः स्वयं सुकृतिनां भवनेषु अलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवि विश्वम्. किं वर्णयाम तव रूपमचिन्त्यमेथ किं च अतिवीर्यम् असुरक्षयकारि भूरि किं च आहवेषु चरितानि तव अद्भुतानि सर्वेषु देवि असुरदेवगणाधिकेषु हेतुस्तमस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिः अपि अपारा सर्वाश्रया अखिलमिदं जगत् अंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरथा समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासी वै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वम् अत एव जनैः स्वदा च या मुक्तिहेतुः अविचिन्त्यं महाव्रता त्वम् अभ्यस्यसे सुनियत इन्द्रिय तत्त्वसारैः मोक्षार्थिभिः मुनिभिः अस्तसमस्तदोषैः विद्यासी सा भगवती परमा हि देवी शब्दात्मिका सुविमल ऋक् यजुषां निधानं उद्गीत रम्य पदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदित अखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौः असङ्गा श्रीकैटभारि हृदय एककृता अधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रकृतम् आत्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं प्रकुटीकरालम् उद्यच्छशाङ्कसदृशच्छवि यत्न सद्यः प्राणान् मुमोच महिषस्तद अतीव चित्रं
कैः जीव्यते हि कुपित अन्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यद् अस्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृत आत्मज भृत्यदारा येषां सदा अभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि अध्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिम् अतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदा आर्द्रचित्ता ये बिर्हतैः जगत् उपैति सुखं तथा एते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युम् अधिगम्य धिमं प्रयान्तु मत्वा इति नूनं महितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्व असुरान् अरिषु यत् प्रकिनोषि शस्त्रं लोकान् प्रयान्तु रिपवो अपि हि शस्त्रपूताः इत्थं मतिर्भवति तेषु अपि ते अतिसाध्वी खड्गप्रभा निकर विस्फुरणैः तथा उग्रैः शूलाग्रकान्तिनिवहेन दृशो असुराणां यन्नागता विलयम् अंशुमद् इन्दुकण्ड योग्याननं तव विलोकयतां तदा एतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथा एतद् अविचिन्त्यम् अतुल्यम् अन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिषु अपि प्रकटिता एव दया त्वया इत्थं केनोपमा भवतु ते अस्य पराक्रमस्य रूपं च शत्रुभयकारी अतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्ध्नि ते अपि हत्वा नीता दिवं रिपुगणा भयमपि अपास्थम् अस्माकम् उन्मद सुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन च अम्बिके घण्टास्वनेन नक्पाहि चापज्जानिस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेन आत्मशूलस्य उत्तरस्यां तथा ईश्वरी सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि च अत्यर्थघोराणि तैः रक्ष अस्मान् तथा भुवं खड्गशूलगदादीनि यानि च अस्त्राणि ते अम्बिके करपल्लवसङ्गीनि तैः अस्मान् रक्ष सर्वतः ऋषिरुवाच एवं सुतासुरैर्दिव्यैः कुसुमैः नन्दनोद्भवैः अर्चिता जगतां दात्री तथा गन्धानुलेपनैः भक्त्या समस्तैः त्रिदशैः दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देवी उवाच व्रियतां त्रिदशाः सर्वे यद् अस्मत्तः अभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते यदयं निहतः शत्रुः अस्माकं महिषासुरः यदि चापि वरो देयः त्वया अस्माकं महेश्वरी संस्मृता त्वं नः हिंसेताः परम आपदः यश्च मर्त्यः स्तवैः एभिः त्वां स्तोष्यति अमलानने तस्य वित्तरुद्धिविभवैः धनधारादिसम्पदां वृद्धये अस्मत्प्रसन्ना त्वं भवेताः सर्वदा अम्बिके ऋषिर्वाच इति प्रसादिता देवैः जगतो अर्थे तथा आत्मनः तथा इति उक्त्वा भद्रकाली बभूव अन्तर्हिता नृप इति एतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यः जगत्त्रयहितैषिणी पुनश्च गौरी देहात्सा समुद्भूता यथाभवत् वदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी तच्छृणुस्व मया आख्यातं यथावत् कथयामि ते। जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। उत्तमचरित्रं महासरस्वती ध्यानं विनियोगः।
ॐ अस्य श्री उत्तमचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप्छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुश्च सायकं हस्ताब्जैर्दधतीं गणान्तविलसत् शीतांशुतुल्यप्रभा गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वाम् अत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम्। पंचमोऽध्यायः देवी दूतसंवादः। ओं नमः चण्डिकायै। ओं क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् तौ एव सूर्यतां तद्वत् अधिकारं तथा ऐन्दवं कौबेरम् अथ याम्यं च चक्राते वरुणस्य च तौ एव पवनऋद्धिं च चक्रतुः वह्निकर्म च ततो देवा विनिर्दूताः भ्रष्टराज्या पराजिताः हृत अधिकाराः त्रिदशाः ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्ति अपराजितां तस्य तया अस्माकं वरो दत्तः यथा आपत्सु स्मृता अखिलाः भवतां नाशयिष्यामि तत्क्षणात् परम आपदः इति कृत्वा मतिं देवाः हिमवन्तं नगेश्वरं जग्मुः तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै च इन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्य अतिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमाया इति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतना इत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता
संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैर्पूर्वमभीष्ट संश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि अभिहन्तु च आपदः या साम्प्रतं च उद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदः भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौतो ये जाह्नव्या नृपनन्दन सा अब्रवीतान् सुरान् सुब्रूः भवद्भिः स्तूयते अत्र का शरीरकोशतः च अस्याः समुद्भूता अब्रवीत् शिवा स्तोत्रं मम एतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्बेन पराजितैः शरीरकोशात् यत्तस्याः पार्वत्या निःसृता अम्बिका कौशिकी इति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा अभूत् सापि पार्वती कालिका इति समाख्याता हिमाचलकृता आश्रया ततो अम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डश्च वृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय च आख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलं नैव तादृक् क्वचित् रूपं दृष्टं केनचित् उत्तमं न्यायतां कापि असौ देवी गृह्यतां च असुरेश्वर स्त्रीरत्नम् अतिचारु अङ्गी द्योतयन्ती दिशस्तुषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयः गज अश्वादीनि वै प्रभो त्रैलोक्ये तु समस्त साम्प्रतं भान्ति ते गृहे ऐरावत समानीतः गजरत्नं पुरन्दरात् पारिजाततरुश्च अयं तथा एव उच्चैश्रवाहयः विमानं हंसयुक्तं एतत् तिष्ठति ते अङ्गणे रत्नभूतम् इह आनीतं यदा आसीत् वेदसः अद्भुतं निधिरेष महापद्मः समानीतः धनेश्वरात् किञ्जल्किनीं ददौ च अब्धिः मालाम् अम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावि तिष्ठति तथा अयं स्यन्दनवरः यः पुरा आसीत् प्रजापतेः मृत्योः उरुक्रान्तिदा नाम शक्तिः ईशत् त्वया हृता मृत्योः उत्क्रान्तिदा नाम शक्तिरीशा त्वया हृता पाशसलिलराजस्य भ्रातुः तव परिग्रहे निशुम्भस्य अब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यं अग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तानि आहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मात् न गृह्यते ऋषिरुवाच निशम्य इति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति च वक्तव्या सा गत्वा वचनात्मम यथा च अभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्र आस्ते शैलोद्देशे अतिशोभने सा देवी तां ततप्राह श्लक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भः त्रैलोक्ये परम ईश्वरः दूतो अहं प्रेषितस्तेन त्वत्सकाशम् इह आगतः अव्याहत आज्ञः सर्वासु यः सदा देवयोनिषु निर्जित अखिल दैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यम् अखिलं मम देवावशानुगाः यज्ञभागान् अहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यानि अशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमथन उद्भूतम् अश्वरत्नं मम
अमरैः उच्चैश्रवससज्ञं तत् प्रणिपत्य समर्पितं। यानि च अन्यानि देवेषु गन्धर्वेषु उरगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं। सा त्वम् अस्मान् उपागच्छ यतो रत्नभुजो वयं। मां वा मम अनुजं वापि निशुम्भम् उरुविक्रमं भज त्वं चञ्चल अपाङ्गी रत्नभूता असि वै यतः। परम ऐश्वर्यम् अतुलं प्राप्स्यसे मत्परिग्रहात्। एतद्बुद्ध्या सम् आलोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच। इत्युक्ता सा तदा देवी गम्भीर अन्तस्मिता जगौ। दुर्गा भगवती भद्रा यया इदं धार्यते जगत्। देवी उवाच। सत्यमुक्तं त्वया न अत्र मिथ्या किञ्चित् त्वया उदितं। त्रैलोक्य अधिपतिः शुम्भः निशुम्भश्चापि तादृशः। किं तु अत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं। श्रूयताम् अल्पबुद्धित्वात् प्रतिज्ञा या कृता पुरा। यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे वर्था भविष्यति। तदा आगच्छतु शुम्भो अत्र निशुम्भो वा महासुरः। मां जित्वा किं चिरेण अत्र पाणिं गृह्णातु मे लघु। दूत उवाच। अभिलिप्ता असि मा एवं त्वं देवी ब्रूहि मम अग्रतः। त्रैलोक्ये कः पुमान् तिष्ठेत् अग्रे शुम्भनिशुम्भयोः। अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वम् एकिका। इन्द्राद्या सकला देवाः तस्तुः येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं। सा त्वं गच्छ मयैव उक्ता पार्श्वं शुम्भनिशुम्भयोः। केशाकर्षण निर्धूत गौरवा मा गमिष्यसि। देवी उवाच। एवमेतद्बली शुम्भः निशुम्भश्च अतिवीर्यवान्। किं करोमि प्रतिज्ञा मे यद् अनालोचिता पुरा। सत्वं गच्छ मया उक्तं ते यद् एतत् सर्वमादृतः। तद् आचक्ष्व असुरेन्द्राय स च युक्तं करोतु तत्। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देव्या दूतसंवादो नाम पञ्चमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः धूम्रलोचनवधः। ओं नमश्चण्डिकायै ध्यानम्। ओं नागाधीश्वरविष्टरां फणिफण उत्तंस उरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ओं ऋषिरुवाच। इत्याकर्ण्य वचो देव्याः स दूतो अमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यम् आकर्ण्य असुरराट् स क्रोधः प्राह दैत्यानाम् अधिपं धूम्रलोचनं। हे धूम्रलोचन आशु त्वं स्वसैन्यपरिवारितः तामानय बलात् दुष्टां केशाकर्षणविह्वलां। तत्परित्राणदः कश्चित् यदि वा उत्तिष्ठते अपरः स हन्तव्यो अमरो वापि यच्छः गन्धर्व एव वा। ऋषिरुवाच। तेन आज्ञप्तः ततः शीघ्रं स दैत्यः धूम्रलोचनः वृतः षष्ट्या सहस्राणाम् असुराणां द्रुतं ययौ। स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगाद उच्चैः प्रयाहि इति मूलं शुम्भनिशुम्भयोः। न चेत् प्रीत्या अद्य भवति मद्भर्तारम् उपैष्यति ततो बलान् नयामि एष केशाकर्षणविह्वलाम्। देवी उवाच। दैत्येश्वरेण प्रहितः बलवान् बलसंवृतः बलात् नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच। इत्युक्तः सो अभ्यधावत्ताम् असुरः धूम्रलोचनः हुङ्कारेणैव तन्भस्म सा च अकरोत् अम्बिका ततः। अथ क्रुद्धं महासैन्यम् असुराणां तथा अम्बिका ववर्षसायकैः तीक्ष्णैः तथा शक्तिपरश्वदैः। ततो दुतसटः कोपात् कृत्वा नादं सुभैरवं पपात असुरसेनायां सिंहः देव्या स्ववाहनः कांश्चित् करप्रहारेण दैत्यान् आस्येन च अपरान् आक्रम्य च अधरेण अन्यान् स जगान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक्।
विच्छिन्नबाहुशिरसः कृताः तेन तथा अपरे पपौच रुधिरं कोष्ठात् अन्येषां दुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्याः वाहनेन अतिकोपिना श्रुत्वा तमसुरं दैत्या निकतं धूम्रलोचनं बलं च क्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरित अधरः आज्ञापयामास सतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैः बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेषु आकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा अशेष आयुधैः सर्वैः असुरैः विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रम् आगम्य तां बद्ध्वा गृहीता ताम् अथ अम्बिकाम्। ओम जय जय श्री मार्कंडेय पुराणे सावनिके मन्वन्तरे देवी महात्म्ये शुम्भ निशुम्भ सेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। सप्तमोऽध्यायः चण्डमुण्डवधः। ओम नमश्चण्डिकायै ध्यानम्। ओम ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तएकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम्। ओम ऋषिरुवाच आज्ञाप्ताः ते ततः दैत्याः चण्डमुण्डपुरोगमाः चतुरङ्गलबल उपेताः ययुः अभ्युदययुध्यत आयुधाः ददृशस्ते ततो देवीं ईषत् हासां व्यवस्थितां सिंहस्य उपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समाधातुम् उद्यमं चक्रुः उद्यताः आकृष्ट च चाप असिधराः तथा अन्ये तत्समीपगाः ततः कोपं चकार उच्चैः अम्बिका तान् अरीन् प्रति कोपेन च अस्याः वदनं मषीवर्णम् अभूत् तथा भ्रुकुटिकुटिला तस्याः ललाटफलकात् उद्धृतं कालीकरालवदना विनिष्क्रान्त असिपाशिनी विचित्र कट्वांगधरा नरमाला विभूषणा द्वीपी चर्म परिधाना शुष्क मांस अतिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्न आरक्तनयना नाद आपूरित दिङ्मुखा सा वेगेन अभिपतिता गादयन्ती महासुरान् सैन्ये तत्र सुरारीणा अभक्षयत तद्बलं पार्ष्णिग्राह अंकुशग्राही योधघण्टा समन्वितान् सम आधाय एकहस्तेन मुखे चिक्षेप वारणान् तथैव योद्धुं तुरगैः रथं सारथिना सह निक्षिप्य वक्त्रे दशनैः चर्वयन्ती अतिभैरवम् एकं जग्राह केशेषु ग्रीवायाम् अथ च अपरं पादेन आक्रम्य चैव अन्यम् उरसा अन्यम् अपोतयत् तैः मुक्तानि च शस्त्राणि महा अस्त्राणि तथा असुरैः मुखेन जग्राह रुषा दशनैः मथितानि अपि बलिनां तद्बलं सर्वम् असुराणां दुरात्मनां ममर्द अभक्षयत् च अन्यांश अताडयत् तथा असिना निहताः केचित् कट्वाङ्गताडिताः जग्मुः विनाशमसुराः दन्त अग्राभिः हताः तथा क्षणेन तद्बलं सर्वम् असुराणां निपातितं दृष्ट्वा चण्डो अभिदुद्राव तां काळीम् अतिभीषणां शरवर्षैः महाभीमैः भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डश्चिप्तैः सहस्रशः तानि चक्राणि अनेकानि विषमानानि तन्मुखं बभुः यथा अर्कबिम्बानि सुबहूनि गणोदरं ततो जहास अतिरुषा भीमं भैरवनादिनी कालीकराळवक्त्रान्तः ददर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डम् अधावत गृहीत्वा च अस्य केशेषु शिरस्तेन असिना अचिनत् अथ मुण्डो अभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमपि अपातयद् भूमौ सा खड्ग अभिहतं रुषा
हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो बेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्ड अट्टहास मिश्रम् अभ्येत्य चण्डिकां मया तव अत्र उपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि। ऋषिरुवाच तौ आनीतौ तथो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वम् उपागता चामुण्डा इति ततो लोके ख्याता देवी भविष्यसि। जय जय श्री मार्कण्डेय पुराणे सावनिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः रक्तबीजवधः। ओं नमः चण्डिकायै ध्यानम्। ॐ अरुणां करुणातरङ्गिदाक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिमिरावृतां मयूकैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शयितेषु असुरेश्वरः ततः कोपपराधीन चेताः शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः अद्य सर्वबलैः दैत्याः षडशीतिः उद आयुधाः कम्बूनां चतुरशीतिः निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि 50 असुराणां कुलानि वै 100 कुलानि दौम्राणां निर्गच्छन्तु मम आज्ञया कालकादौर्हृदा मौर्याः कालकेयाः तथा असुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इति आज्ञाप्य असुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैः बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं जास्वनैः पूरयामास धरणी गगन अन्तरं ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका च उपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैः भीषणैः काली जिज्ञे विस्तारित आनना तं निनादम् उपश्रुत्य दैत्यसैन्यचतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन् अन्तरे भूप विनाशाय सुरद्विषां भवाय अमरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मा ईश गुह विष्णूनां तथा इन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिः असुरान् योद्धुम् आययौ हंसयुक्तविमानाग्रे स अक्षसूत्रकमण्डलुः आयाता ब्रह्मणशक्तिः ब्रह्माणि सा अभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महा अहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुम् अभ्याययौ दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिः गरुडोपरि संस्थिता शङ्खचक्र गदाशार्ङ्ग खड्गहस्ता अभ्युपाययौ यज्ञवाराहम् अतुलं रूपं या बिभ्रतो हरेः शक्तिः सापि आययौ तत्र वाराहीं बिभ्रतीं तनुं नारसिंही नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैव ऐन्द्री गजराज उपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रः तथैव सा ततः परिवृतः ताभिः ईशानः देवशक्तिभिः हन्यतामसुराः शीघ्रं मम प्रीत्या आहचण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्ता अतिभीषणा चण्डिका शक्ति अत्युग्रा शिवा शतनिनादिनी सा च आह धूम्रजटिलम् ईशानम् अपराजिता दूत त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवौ अतिगर्वितौ ये च अन्ये दानवाः तत्र युद्धाय समुपस्थिताः त्रैलोक्यम् इन्द्रो लभतां देवा सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बल अवलेपात् अथ चेत्
भवन्तः युद्धकाङ्क्षिणः तदा आगच्छत तृप्यन्तु मच्छिवाः पिशिते नमः। यतो नियुक्तः दौत्येन तया देव्या शिवः स्वयं शिवदूती इति लोके अस्मिन् ततः सा ख्यातिमागता। ते अपि श्रुत्वा वशो दैत्याः शर्व आख्यातं महासुराः अमर्षपूरिता जग्मुः यत्र कात्यायनी स्थिता। ततः प्रथममेव अग्रे शक्ति रुष्टि वृष्टिभिः ववर्षुः उद्धत अमर्षाः तां देवीम् अमरारयः। सा च तान् प्रहितान् बाणान् शूलशक्ति परश्वदान् चिच्छेदलीलया आत्माथ धनुर्मुक्तैर्महा इषुभिः। तस्य अग्रतस्तथा काळी शूलपातविदारितान् खट्वाङ्गबोधितांश अरीन् कुर्वती व्यचरत्तदा। कमण्डलुजल आक्षेप हत वीर्यान् हत ओजसः ब्रह्माणि च अकरोत् शत्रून् येन स्मदावती। माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगान कौमारी तथा शक्ति अतिकोपना। ऐन्द्रीकुलिशपातेन शतसो दैत्यदानवाः पेतुः विदारिताः पृथ्व्यां रुधिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ताः दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतन् चक्रेण च विदारिताः नखैः विदारितांश्च अन्यान् भक्षयन्ति महा असुरान्। नारसिंही चचार आजौ नादापूर्ण दिगम्बरा चण्ड अट्टहासैः असुराः शिवदूती अभिदूषिताः। पेतुः पृथिव्यां पतितांस्तान् चखाद अतसा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा अभ्युपायैः विविधैः न ईशुः देवारिसैनिकाः। पलायनपरान् दृष्ट्वा दैत्यान् मातृगण अर्दितान् योद्धुम् अभ्याययौ क्रुद्धः रक्तबीजः महासुरः। रक्तबिन्दुर्यदा भूमौ पतति अस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणः तदा असुरः। युयुधे स गदापाणिः इन्द्रशक्त्या महा असुरः। ततश्च ऐन्द्री स्ववज्रेण रक्तबीजम् अताडयत्। कुलिशेन आहतस्य आशु बहुशुश्रावशोणितं समुत्तस्तुः ततो योधाः तद्रूपाः तत्पराक्रमाः यावन्तः पतिताः तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषाः जाताः तद्वीर्यबलविक्रमाः। ते च अपि युयुधुः तत्र पुरुषाः रक्तसम्भवाः समं मातृभिः अति उग्र शस्त्रपात अतिभीषणं पुनश्च वज्रपातेन क्षतम् अस्य शिरो यदा बवाह रक्तं पुरुषाः ततो जाताः सहस्रशः। वैष्णवी समरे च एनं चक्रेण अभिजगानः गदया ताडयामास ऐन्द्रीतम् असुरेश्वरं। वैष्णवी चक्रभिन्नस्य रुधिरस्राव संभवैः सहस्रशः जगद्व्याप्तं तत्प्रमाणैः महा असुरैः शक्त्या जगान कौमारी वाराही तथा असिना माहेश्वरी त्रिशूलेन रक्तबीजं महा असुरं सचापि गदया दैत्यः सर्वा एव अहनत्पृथक्। मातृः कोपसमाविष्टाः रक्तबीजः महा असुरः तस्य आहतस्य बहुधा शक्तिः शूलादिभिः भुवि पपात यो वै रक्त ओगः तेन आसन् शतशः असुराः। तैश्च असुर सम्भूतैः असुरैः सकलं जगत् व्याप्तम् आसीत्। ततो देवाः भयम् आजग्मुः उत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काళीं चामुण्डे विस्तीर्णं वदनं कुरु मत्शस्त्रपातसम्भूतान् रक्तबिन्दून् महा असुरान्। रक्तबिन्दोः प्रतीचत्वं वक्त्रेण अनेन वेगिना भक्षयन्ति चररणे तद् उत्पन्नान् महा असुरान्। एवं एष क्षयं दैत्यः क्षीणरक्तः गमिष्यति भक्ष्यमाणः
भक्ष्यमाणाः त्वया च उग्राः न च उत्पत्स्यन्ति च अपरे इत्युक्त्वा तां ततो देवी शूलेन अभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो असौ आजगान अथ गदया तत्र चण्डिका न च अस्या भेदनं चक्रे गदापात अल्पिकामपि तस्य आहतस्य देहात्तु बहुशुस्रावशोणितं यतस्ततः तद्वक्त्रेण चामुण्डा सम्प्रतीचति मुखे समुद्गता ये अस्याः रक्तपातात् महा असुराः ताश्चकाद अथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैः असिभिः वृष्टिभिः जगान रक्तबीजं तं चामुण्डा पीतशोणितं स पपात महीपृष्ठे शस्त्रसङ्गसमाहतः नीरक्तश्च महीपाल रक्तबीजो महा असुरः ततस्ते हर्षम् अतुलम् अवापुः त्रिदशा नृप तेषां मातृगणो जातः ननर्त असृ मद उद्गतः। ओम इति जय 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 श्री मार्कण्डेय पुराणे सावनिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ नवमोऽध्यायः निशुम्भवधः। ओं नमश्चण्डिकायै ध्यानम्। ओं बन्धूककाञ्चननिभं रुचिर अच्छमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणम् इन्दुशकल आभरणं त्रिनेत्रम् अर्धाम्बिका ईशमनिशं वपुराश्रयामि। ओं राजोवाच विचित्रम् इदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितं भूयः च इच्छामि अहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्च अतिकोपनः। ऋषिर्वाच चकार कोपम् अतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेषु अन्येषु च आहवे हन्यमानं महासैन्यं विलोक्य अमर्षम् उद्वहन् अभ्यधावन् निशुम्भो अथ मुख्यया असुरसेनया तस्य अग्रतः तथा पृष्ठे पार्श्वयोश्च महा असुराः सन्दष्ट ओष्ठपुटाः क्रुद्धाः हन्तुं देवीम् उपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धम् अतीव आसीत् देव्या शुम्भनिशुम्भयोः शरवर्षम् अतीव उग्रं मगयोः इव वर्षतोः चिच्छेदाः तान् शरान् ताभ्यां चण्डिका स्वशरोत्करैः चाताडयामास च अङ्गेषु शस्त्रवोगैः असुरेश्वरौ। निशुम्भो निशितं खड्गं चर्म च आधाय सुप्रभम् अताडयत् मूर्ध्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेण असिम् उत्तमं निशुम्भस्य आशु चिच्छेद चर्म चापि अष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसो असुरः तामपि अस्य द्विधा चक्रे चक्रेण अभिमुखागता कोप आत्मातः निशुम्भो अथ शूलं जग्राह दानवः आयातं मुष्टिपातेन देवी तच्चापि अचूर्ययत् आविद्य अथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तम् आयान्तं दैत्यपुङ्गवम् आहत्य देवी बाणओगैः अपातयतमभूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातरि अतीव संक्रुद्धः प्राययौ हन्तुमम्बिकां स रतस्तः तथा अति उच्चैः गृहीत परम आयुधैः भुजैः अष्टाभिः अतुलैः व्याप्य अशेषं बभौ नभः तम् आयान्तं सम् आलोक्य देवी शङ्खम् अवादयत् झशब्दं चापि धनुषः चकार अतीव दुस्सहं पूरयामास ककुभः निजघण्टास्वनेन च
समस्तदैत्यसैन्यानां तेजोवदविदायिना ततः सिंहो महानादैः त्याजित इव महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं श्माम् अताडयत् खनाभ्यां तन्निनादेन प्राक्स्वनाः ते तिरोहिताः अट्टाट्टहासम् अशिवं शिवदूती चकारः तैः शब्दैः असुराः त्रेसुः शुम्भः कोपं परं ययौ धुरात्मन् तिष्ठ तिष्ठ इति व्याजहार अम्बिका यदा तदा जयेति अभिहितं देवैः आकाशसंस्थितैः शुम्भेन आगत्य या शक्तिः मुक्त्वा ज्वाला अतिभीषणा आयान्ति वह्निकूठाभा सा निरस्ता महा उल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्गात निस्वनः घोरः जितवान् अवनीपते शुम्भमुक्तान् शरान् देवी शुम्भः तत्प्रहितान् शरान् चिच्छेद स्वशरैः उग्रैः शतशो अथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेन अभिजगानतं स तदा अभिहतः भूमौ मूर्छितः निपपातः ततो निशुम्भः सम्प्राप्य चेतनाम् आत्थकार्मुकः आजगान शरैर्देवी कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयुतं धनुजेश्वरः चक्रायुधेन दितिजः छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदाम् आदाय चण्डिकाम् अभ्यधावत वैहल्तुं दैत्यसेनासमावृतः तस्य आपतत एव आशु गदां चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं सम् आयान्तं निशुम्भम् अमरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयात् निःसृतो अपरः महाबलः महावीर्यः तिष्ठ इति पुरुषो वदन् तस्य निष्क्रामतः देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो असौ अपतद्भुवि ततः सिंहश्चखाद उग्रं दंष्ट्राच्छुण्ण शिरोदरान् असुरान् स्थान् तथा काली शिवदूती तथा अपरान् कौमारी शक्तिनिर्भिन्नाः केचित् न ईशुः महा असुराः ब्रह्माणि मन्त्रपूतेन तोयेन अन्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुः तथा अपरे वाराही तुण्डगातेन केचित् चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्याः दानवाकृताः वज्रेण च ऐन्द्री हस्ताग्र विमुक्तेन तथा अपरे केचित् विनेशुः असुराः केचित् नष्टा महा आहवात् भक्षिताश्च अपरे काली शिवदूती मृगाधिपैः। ओम इति जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ दशमोऽध्यायः शुम्भवधः। ओं नमश्चण्डिकायै ध्यानम्। ओम उत्तप्त हेमरुचिरां रविचन्द्रवह्निनेत्रां धनुःशरयुध अंकुशपाशशूलं रम्यैर्भुजैः ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृत इन्दुलेखाम्। ओं ऋषिरुवाच निशुम्भं निगतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भक्रुद्धः अब्रवीत् वचः बल अवलेपात् दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे या अतिमानिनी। देवी उवाच एक एव अहं जगति अत्र द्वितीया कामम अपरा पश्येथाः दुष्ट मय्येव विशन्त्यः मद्विभूतयः। ततः समस्ताः ताः देव्यः ब्रह्माणि प्रमुखालयं तस्या देव्याः तनौ जग्मुः एक एव आसीत् तदा अम्बिका। देवी उवाच अहं विभूत्या बहुभिः इह रूपैः यदा स्थिता तत्संहृतं मया एक एव तिष्ठामि आजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्याः शुम्भस्य च उभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणं शरवर्षैः शितैः शस्त्रैः तथा अस्त्रैश्चैव दारुणैः तयोः युद्धम् अभूद्भूयः सर्वलोकभयङ्करं दिव्यानि अस्त्राणि शतशः मुमुचे यानि अथ अम्बिका भञ्जतानि दैत्येन्द्रः तत्प्रतिघातकर्तृभिः मुक्तानि तेन च अस्त्राणि दिव्यानि परमेश्वरी भभञ्जलीलया एव उग्र हुङ्कार उच्चारणादिभिः
ततः शरशतैः देवीम् आच्छादयतसो असुरः सापि तत्कुपिता देवी धनुश्चिच्छेद च इषुभिः छिन्ने धनुषि दैतेन्द्रः तथा शक्तिम् अथ आददे चिच्छेद देवी चक्रेण तामपि अस्य करे स्थितां ततः खड्गम् उपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तथा देवीं दैत्यानाम् अधिपेश्वरः तस्य आपतत एव आशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शितैर्बाणैः चर्म च अर्ककर आमलम् हताश्वः स तदा दैत्यः छिन्नधन्वा विसारथिः जग्राह मुद्गरं घोरम् अम्बिका निधन उद्यतः चिच्छेद आपततः तस्य मुद्गरं निशितैः शरैः तथापि सो अभ्यधावत्तां मुष्टिम् उद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्याः तं चापि च देवी तलेन उरसि अताडयत् तलप्रहार अभिहतः निपपात महीतले स दैत्यराजः सहसा पुनरेव तथा उत्थितः उत्पत्य च प्रगृह्य उच्चैः देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं के तथा दैत्यः चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनि विस्मयकारकं तथो नियुद्धं सूचितं कृत्वा तेन अम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले स क्षिप्तः धरणीं प्राप्य मुष्टिम् उद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधन इच्छया तम् आयान्तं तथो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गत असुः पपात उर्व्यां देवी शूल अग्रविक्षतः चालयन् सकलां पृथ्वीं स अब्धिद्वीपां सपर्वतां ततः प्रसन्नम् अखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यम् अतीव आप निर्मलं च अभवन्नभः उत्पादमेघाः स उल्काः ये प्राग् आसन्ते शमं ययुः सरितो मार्गवाहिन्यः तथा आसन् तत्र पातिते तथो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुः निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयन् तथैव अन्ये ननृतुश्च अप्सरोगणाः ववुः पुण्यास्तथा वाताः सुप्रभो अभूत् दिवाकरः। ओम ऐमिति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम दशमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ एकादशोऽध्यायः देवी स्तुतिः। ओं नमश्चण्डिकायै ध्यानम्। ओं बालरविद्युतिं इन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाश अभीतिकरां प्रभजे भुवनेशीम्। ओं ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे स इन्द्रासुरावन्निपुरोगमास्तां कात्यायनीं तुष्टुविष्टलाभात् विकाशि वक्त्राब्ज विकाशित आशाः। देवी प्रपन्नार्तिहरे प्रसीद मातः जगतो अखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृष्णमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिः अनन्तवीर्या विश्वस्य बीजं परमासि मायां सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुविमुक्तिहेतुः विद्या समस्ताः तव देवी भेदाः श्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बया एतत् का ते स्तुतिः स्तव्य परोक्तिः। सर्वभूता यथा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तो परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्ग अपवर्गदे देवी नारायणि नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्य उपरतौ शक्ते नारायणि नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्य आर्तिहरे देवी नारायणि नमोस्तुते हंसयुक्त विमानस्ते ब्रह्माणि रूपधारिणि कौशाम्बच्छरिके देवी नारायणि नमोस्तुते त्रिशूलचन्द्र अहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे अनगे कौमारी रूपसंस्थाने नारायणि नमोस्तुते शङ्खचक्र गदाशार्ङ्ग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोस्तुते गृहीत उग्र महाचक्रे दंष्ट्रा उद्धृत वसुन्धरे
सुन्दरे वाराहरूपिणी शिवे नारायणि नमोस्तुते नृसिंहरूपेण उग्रेण हन्तुं दैत्यान् कृत उद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे च ऐन्द्री नारायणि नमोस्तुते शिवदूतिस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषिणे चामुण्डे मुण्डमदने नारायणि नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टिस्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोस्तुते मेधे सरस्वती वरे भूति बाब्रवीतामसि नियते त्वं प्रसीद ईशे नारायणि नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यत्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोस्तुते ज्वालाकरालमत्युग्रम् अशेष असुरसूदनं त्रिशूलं पातु नो भीतेः भद्रकाली नमोस्तुते हिनस्ति दैत्य तेजांसि स्वरेण आपूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यः नः सुधानिव असुर अस्रग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयं रोगानशेषानपहंसि तुष्टारुष्ठातु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपत्नराणां त्वामाश्रिता हि आश्रयतां प्रयान्ति एतत्कृतं यत्खदनं त्वया अद्य धर्मद्विषां देवि महासुराणां रूपैरनैकैः बहुधा आत्ममूर्तिं कृत्वा अम्बिके तत्प्रकरोति का अन्यां विद्यासु शास्त्रेषु विवेकदीपेषु आदेषु वाक्येषु च खात्वदन्या ममत्वगर्ते अतिमहान्धकारे विभ्रामयति एतदतीव विश्वं रक्षांसि यत्र उग्रविशाश्च नागाः यत्र अरयः दस्युबलानि यत्र दावानलो यत्र तथा अब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसि इति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नः हरिभीतेः नित्यं यथा असुरवधात् अधुनैव सद्यः पापानि सर्वजगतां प्रशमं नय आशु उत्पादपातकजनितां च महा उपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनां ईढ्ये लोकानां वरदा भव देवी उवाच वरदागं सुरगणाः वरं यन्मनसा इच्छत तं वृणुध्वं प्रयच्छामि जगताम् उपकारकं देवावूचुः सर्वबाधा प्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं देवी उवाच वैवस्वते अन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैव अन्यौ उत्पत्स्येते महा असुरौ नन्दगोपगृहे जाताः यशोदा गर्भसम्भवाः ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरपि अतिरौद्रेण रूपेण पृथ्वीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याः च तान् उग्रान् वैप्रचित्तान् महासुरान् रक्तदन्ता भविष्यन्ति दाडिमी कुसुमोपमा ततो मां देवताः सर्वे मर्त्यलोके च मानवाः स्तुवन्तः व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च वार्षिक्याम् अनावृष्ट्याम् अनम्बसि मुनिभिः संस्तुता भूमौ सम्भविष्यामि अयोनिजा ततः शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीम् इति मां ततो अहम् अखिलं लोकम् आत्मदेहसमुद्भवैः भरिष्यामि सुराः शाकैः आवृष्टेः प्राणधारकैः शाकम्भरी इति विख्यातिं तदा यास्यामि अहं भुवि तत्रैव च वदिष्यामि दुर्गम् आख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्च अहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्ति आनम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा अरुण आख्यः त्रैलोक्ये महाबाधां करिष्यति तदा अहं भ्रामरं रूपं कृत्वा असङ्ख्येयषट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरी इति च मां लोकाः तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधाः दानवोत्था भविष्यति तदा अवतीर्य अहं करिष्यामि हरिसंक्षयम् ऐमोम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या स्तुति नाम 11 सर्वं जगदम्बार्पणमस्तु।
अथ द्वादशोऽध्यायः फलस्तुतिः। ॐ नमः चण्डिकायै ध्यानम्। ॐ विद्युद्धाम समप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवाळकेटविलसत् हस्ताभिः आसेवितां हस्तैश्चक्रगदासीकेटविशिकांश्चापं गुणं तर्जनीं बिभ्राणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देवी उवाच येभिः स्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि असंशयं। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां च एकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यम् उत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृत उत्था न च आपदः भविष्यति न दारिद्र्यं न चैव इष्टवियोजनं शत्रुतः न भयं तस्य दस्युतः वा न राजतः न शस्त्र अनल तोय ओगात् कदाचित् सम्भविष्यति। तस्मात् मम एतत् माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्ति अयनं हि तत् उपसर्गान् अशेषांस्तु महामारी समुद्भवाम्। तथा त्रिविधम् उत्पातं माहात्म्यं शमयेत् मम यत्र एतत् पठ्यते सम्यक् नियम्य आयतने मम सदा न विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं मम एतच्चरितम् उच्चार्यं श्राव्यमेव च जानता अजानता वापि बलिपूजां तथा कृतां प्रतीचिष्यामि अहं प्रीत्या वह्निहोमं तथा कृतं। शरत्काले महापूजा क्रियते याचवार्षिकी तस्यां मम एतत् माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्व बाधा विनिर्मुक्तः धन धान्य सुत अन्वितः मनुष्यः मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा मम एतत् माहात्म्यं तथा च उपपत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं च उपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु च उग्रासु माहात्म्यं शृणुयात् मम। उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिः दृष्टं सुस्वप्नम् उपजायते। बालग्राह अभिभूतानां बालानां शान्तिकारकं सङ्घातभेते च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानाम् अशेषेणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनात्येव नाशनं। सर्वं मम एतत् माहात्म्यं मम सन्निधिकारकं पशुपुष्प अर्घ्यधूपैश्च गन्धदीपैः तथा उत्तमैः विप्राणां भोजनैः होमैः प्रोक्षणीयैः अकर्निशम् अन्यैश्च विविधैः भोगैः प्रदानैः वत्सरेण या प्रीतिर्मे क्रियते सा अस्मिन् सकृत् सुचरिते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यः जन्मनां कीर्तनं मम। युद्धेषु चरितं यन्मे दुष्ट दैत्य निबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते। युष्माभिः स्तुतयः याश्च ब्रह्म ऋषिभिः कृताः ब्रह्मणा च कृताः तास्तु प्रयच्छन्ति शुभां मतिम्। अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वा वृतः शून्ये गृहीतः वापि शत्रुभिः सिंहव्याघ्र अनुयातः वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन च आज्ञप्तः बध्यः बन्धगतो अपि वा आघूर्णितो वा वातेन स्थितपोते महार्णवे पतत्सु चापि शस्त्रेषु संग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदना अभ्यर्दितोऽपि वा स्मरन् मम एतच्चरितं नरो मुच्येत सङ्कटात्। मम प्रभावात् सिंहाद्याः दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैव अन्तरदीयत। ते अपि देवाः निरातङ्काः स्व अधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुः विनिहत अरयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनी तस्मिन् महा
उग्रे अतुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं। तयैतद्मोह्यते विश्वं सैव विश्वं प्रसूयते। सा याचिता च विज्ञानं तुष्टा रद्दिं प्रयच्छति। व्याप्तं तयैतत् सकलं ब्रह्माण्डं मनुजेश्वर। महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टि भवति अजा। स्थितं करोति भूतानां सैव काले सनातनी। भवकाले नृणां सैव लक्ष्मी वृद्धिप्रदा गृहे। सैव अभावे तदा अलक्ष्मीं विनाशाय उपजायते। सुधा संपोचिता पुष्पैः धूपगन्धादिभिः तथा। ददाति वित्तं पुत्रांश मतिं धर्मं गतिं शुभाम्। इति श्री ओम ऐं इति श्री मार्कण्डेयपुराणे सावनिके मन्वन्तरे देवी महात्म्ये फलश्रुतिर्नाम 12ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। त्रयोदशोऽध्यायः वरप्रदानम्। ओं नमः चण्डिकायै ध्यानम्। ओं बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवर अभीतिः धारयन्तीं शिवां भजे। ओं ऋषिरुवाच एतत्ते कथितं भूव देवी माहात्म्यमुत्तमम्। एवं प्रभावा सा देवी यया इदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वं एष वैश्यश्च तथैव अन्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति च अपरे। तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सा एव नृणां भोगस्वर्ग अपवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरतः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं शंसितव्रतं निर्विण्णः अति ममत्वेन राज्य अपहरणेन च जगाम सद्यः तपसे स च वैश्यो महामुने सन्दर्शनार्थम् अम्बायाः नदीं पुलिन संस्थितः। स च वैश्यः तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां च क्रतुः तस्याः पुष्पधूप अग्नितर्पणैः निराहारौ यत आहारौ तन्मनस्कौ समाहितौ ददतुः तौ बलिं चैव निजगात्र असृक् उच्छितम्। एवं सम् आराधयतोः त्रिभिः वर्षैः यथात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका। देवी उवाच यत्प्रार्थयते त्वया भूप त्वया च कुलनन्दन मत्तः तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपः राज्यम् बिभ्रंशि अन्यजन्मनि अत्रैव च निजं राज्यं हत शत्रुबलं बलात्। सोऽपि वैश्यः ततो ज्ञानं वव्रे निर्विण्णमानसः ममे इति अहम् इति प्राज्ञः सङ्गविच्युतिकारकं। देवी उवाच स्वल्पैः अहोभिः नृपः ते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपून् अस्खलितं तव तत्र भविष्यति। मृतश्च भूयः सम्प्राप्य जन्म देवात् विवस्वतः सावर्णिको नाम मनुः भवान् भुवि भविष्यति। वैश्यवर्य त्वया यश्च वरो अस्मत्तः अभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोः देवी यथा अभिलषितं वरं बभूव अन्तर्हिता सद्यः भक्त्या ताभ्याम् अभिष्टुता। एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः इति दत्त्वा तयोर्देवी यथा अभिलषितं वरं बभूव अन्तर्हिता सद्यः भक्त्या ताभ्याम् अभिष्टुता। एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः इति दत्त्वा तयोर्देवी यथा अभिलषितं वरं बभूव अन्तर्हिता सद्यः भक्त्या ताभ्याम् अभिष्टुता। एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियऋषभः सूर्याज्जन्म समासाद्य सावर्णिर्भवितामनुः सूर्याज्जन्म समासाद्य सावर्णिर्भवितामनुः। ओम ऐं इति श्री मार्कण्डेयपुराणे सावनिके मन्वन्तरे देवी महात्म्ये वरप्रदानं नाम 13ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ तन्त्रोक्तं देवी सूक्तं नमो देवे महादेवे शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै दात्र्यै नमो नमः। ज्योत्स्नायै च इन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्ये प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गभारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्या अतिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु
विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतना इत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां च अखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णं एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानः शुभहेतुरीश्वरी शुभानि भद्राणि अभिहन्तु च आपदः। या साम्प्रतं च उद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः। इति देवी तान्त्रोक्तं सूक्तं देवी सूक्तं सम्पूर्णम्। क्षमा प्रार्थना। अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासो अयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बा इति च उच्चरेत् यां गतिं सम् अवाप्नोति न तां ब्रह्मादयः सुराः। स अपराधो अस्मि शरणं प्राप्तः त्वां जगदम्बिके। इदानीम् अनुकम्प्यो अहं यथा इच्छसि तथा कुरु। अज्ञानात् विस्मृतेः भ्रान्त्या यन्नूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे गृहाण अर्चाम् इमां प्रीत्या प्रसीद परमेश्वरी। गुह्य अतिगुह्य गोप्त्रीत्वं गृहाण अस्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। इति श्रीदुर्गार्पणम् अस्तु। सर्वं जगदम्बार्पणमस्तु।